काषायमं सुकमिव प्रकटं तथा नो माणिक्यकुण्डलरुचिन्ममता विरोधि श्रुत्यन्तसीमनिरतः सुतरां च कास्ति कामाक्षितावककटाक्ष यती स्वरोऽसौ काषायमं सुखकमिव प्रकटं तथा नो माणिक्यकुण्डलरुचिन्ममता विरोधी श्रुत्यन्तः सुतरां च कास्ति कामाक्षि तावककटाक्ष इति स्वरोऽसौ पाषाण एव हरिनीलमणि दिनेषु पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे च किमातस्ते नैमित्तिको जलदमे च किमातस्ते कामाक्षिशून्यमुपमानमपाङ्गलक्ष्म्याः कामा माक्षि शून्यमुपमानमपाङ्गलक्ष्म्याः मा श्रृङ्गारिभ्रमवती सुतरां स शृङ्गारविभ्रमवती सुतरां स लज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्याम कटाक्ष सुषमातवयुक्तमेतत् सुषमातवयुक्तमेतत् कामाक्षि चुम्बति कामाक्षि चुम्बतिदिगम्बरवक्त्रबिम्बम् नीलोत्पलेन मधुपेन च दृष्टिपातः नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षितुल्य इति ते कथमामनन्ति कामाक्षितुल्य इति ते कथमामनन्ति शैत्येन निन्दति यदन्वहमिन्दुपादान् शैत्येन निन्दति यदन्वहमिन्दुपादान् पाथोरुहेण यदसौ कलहायते च पाथोरुहेण यदसौ कलहायते च ओष्ठप्रभापटलविद्रुममुद्रिते ते ओष्ठप्रभापटलविद्रुममुद्रिते ते भ्रुवल्लिबीचि सुभगे मुखकान्तिन्धौ भ्रुवल्लिबीचि सुभगे मुखकान्तिन्धौ कामाक्षिवारि भरपूरणलम्बमान कामाक्षिवारि भरपूरणलम्बमान कालाम्बुवाः सरणिं लभते कटाक्षः कालाम्बुवाः सरणिं लभते कटाक्षः मन्दस्मितैर्धवलितामणिकुण्डलांशु मन्दस्मितैर्धवलितामणिकुण्डलांशु सम्पर्कलोहितरुचिस्त्वदपाङ्गधारा सम्पर्कलोहितरुचिस्त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैर्नवपल्लवैश्च कामाक्षि मल्लिकुसुमैर्नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभातिमाला नीलोत्पलैश्च रचितेव विभातिमाला कामाक्षिशीतलकृपारसनिर्घराम्भाः कामाक्षि शीतलकृपारसनिर्घराम्भः

भिलक्ष्यमाणा दूर्वा कदम्ब कविडम्बन मातनोति दूर्वा कदम्बकविडम्बन मातनोति हृत्पं कजं मम विकासयतु प्रमुश्नन् हृत्पं कजं मम विकासयतु प्रमुश्नन्नुल्लासमुत्पलरुचेस्तमसां निरोद्ध ल्लासमुत्पलरुचेस्तमसां निरोद्धा दोषानुषङ्ग जगतां धुना नः दोषानुजङ्ग दोषानुषङ्ग जगतां धुना नः कामाक्षि दिनोदयस्ते कामाक्षि दिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावक कटाक्षतमःप्ररोहः कामाक्षि तावक कटाक्षतमःप्ररोहक प्रत्यन्मुखं तु नयनं स्तिमितं मुनीनाम् प्रत्यन्मुखं तु नयनं स्तिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रं प्राकाश्यमेव नयतीति परं विचित्रं कामाक्षि वीक्षण रुचायुधि निर्जितं ते कामाक्षि वीक्षण रुचायुधि निर्जितं ते नीलोत्पलं निरवशेष नीलोत्पलं निरवशेष अगत्य तत् श्रवणावतं स आगत्य तत् श्रवणावतं स व्याजेन नूनमभय नूनमभयार्दन मातनोति आश्चर्यमम्ब मदनाभ्युदयावलम्बः आश्चर्यमम्ब मदनाभ्युदयावलम्बः कामाक्षि चञ्चलनिरीक्षण कामाक्षि चञ्चल निरीक्षण चञ्चलनिरीक्षणविभ्रमस्ते धैर्यं विधूय तनुते हृदि रागबन्धं धैर्यं विधूय तनुते हृदि रागबन्धं सिम्भोस्तदेव विपरीततया मुनीनां सिम्भोस्तदेव विपरीततया मुनीनां जिन्तो सकृत्प्रणमतो जगदीड्यतां च जन्तो प्रणमतो जगदीड्यतां च तेजस्वितां च निशितां च मतिं सभायां तेजस्वितां च निशितां च मतिं सभायां कामाक्षिमाक्षिक झरिमि वै च कामाक्षिमाक्षिक झरिमि वै च लक्ष्मीं च पक्ष्मलयति क्षणवीक्षणं ते लक्ष्मीं च पक्ष्मलयति क्षणवीक्षणं ते कादम् विनी न जलानुषङ्गम् खादम्बिनी किमयतेन जलानुषङ्गं भृङ्गावळी न पद्मम् भृङ्गावळी किमुररीकुरुतेन पद्मं किं वा कलिन्दतनया सहतेन गङ्गां किं वा कलिन्दतनया सहतेन गङ्गां कामाक्षि लक्ष्मीः कामाक्षि नतवाक्षिलक्ष्मीः कामाक्षिनिश्च यपदं लक्ष्मीः काकोलपावकतृणीकरणेऽपि का दक्षम् काकोलपावकतृणीकरणेऽपि का दक्षम् कामाक्षि बालकसुधाकर का कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतं ते अत्यन्तशीतलतमोऽप्यनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूररसवर्धितमम्बमोह कार्पण्यपूररसवर्धितमम्बमोह कन्दोद्गतं भवमयं विषपादपं मे कन्दोद्गतं भवमयं विषपादपं मे तुङ्गं तुहिनाद्रिसुते भवत्याः तुङ्गं छिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुठारधारा का कुठारधारा काञ्चीपुरेश्वरि कटाक्षकुठारधारा का कामाक्षि घोर भवरोगचिकित्सनार्थं कामाक्षि घोर भवरोग चिकित्सनार्थं <ắng> मभ्यध्यदेशिककटाक्षभिषत्प्रसादात् तत्रापि देवि लभते सुकृति कदाचित् तत्रापि देवि लभते सुकृति कदाचिदत्यन्तदुर्लभमपाङ्गमहौषधम् ते अत्यन्तदुर्लभमपाङ्गमहौषधं ते कामाक्षिदेसिक कृपाङ्कुरमाश्रयन्तो कामाक्षि नानातपो कृपाङ्कुरमाश्रयन्तो नानातपोनियमनासि तपासबन्धाः नानातपोनियमनासि तपासबन्धाः वासालयं तव कटाक्ष ममुं वासालयं तव कटाक्ष ममुं महान्तो सुखं समधियो विचरन्ति लोके लब्ध्वा सुखं समधियो विचरन्ति क्तिलोके साकूत संलपित संभृतमुग्धहासं साकूत संलपित संभृतमुग्धहासं व्रीडानुराग सहचारी विलोचनं ते व्रीडानुराग सहचारी विलोचनं ते कामाक्षि काम परिपन्थि निमारवीर कामाक्षि काम परिपन्थि निमारवीर साम्राज्य प्रकटीकरोति साम्राज्यविभ्रमदसां प्रकटीकरोति कामाक्षि विभ्रम कामाक्षि विभ्रम ब्रुवल्लि चापकुटिलीकृतिमेव चित्रं भ्रूवल्लिचापकुटिलीकृतिमेव चित्रं स्वाधीनतां तव निनाय शशाङ्कमौले स्वाधीनतां तव निनाय शशाङ्कमौळे रङ्गार्धराद्य सुखलाभमपाङ्गवीरः अङ्गार्धराद्य सुखलाभमपाङ्गवीरः कामान् कुरैकनिलयस्तव का दृष्टिपातः कामान् कुरैकनिलयस्तव का दृष्टिपातः कामाक्षि भक्तमनसां प्रददाति कामान् कामाक्षि भक्तमनसां प्रददाति कामान् रागान्वितस्वयमपि प्रकटीकरोति रागान्वितस्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनां वैराग्यमेव कथमेष महाम्बुनीनां कालाम्बुवाः निवहैः कलहायते ते कालाम्बुवाह निवहैः कलहायते ते कामाक्षि कालि ममदेन सदा कटाक्षः कामाक्षि कालि ममदेन सदा कटाक्षः चित्रं तथापि नितराममुमेव दृष्ट्वा चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमते किलकण्ठः सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिमारतापा कामाक्षि मन्मथरिपुं प्रतिमारतापा मोहान्धकार जलदागमनेन नृत्यं मोहान्धकार जलदागमनेन नृत्यं दुष्कर्मकञ्चुकि कुलं कबलीकरोतु दुष्कर्मकं चुकि कुलं कबलीकरोतु व्यामिश्रमे च करुचिस्त्वदपाङ्गकेकी व्यामिश्रमे च करुचिः स्वदपाङ्गकेकी कामाक्षि मन्मथरिपोरवलोकनेषु कामाक्षि मन्मथ रिपोरवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातं कान्तं पयोजमिव ताव कमक्षिपातं प्रेमागमो दिवसवद्विकचीकरोति प्रेमागमो दिव लज्जाभरो रजनिवन्मुकुलीकरोति लज्जाभरो रजनिवन्मुकुलीकरोति मोको विरिञ्चति परं पुरुषः कुरूपः मोको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पति त्रिदश किं पचानः कन्दर्पति त्रिदशराजति किं पचानः कामाक्षि केवलमुपक्रमकाल एव कामाक्षि केवलमुपक्रमकाल एव लीलातरङ्गितकटाक्षरुच ते लीलातरङ्गितकटाक्षरुच ते नीलालकामधुकरन्ति मनोज्ञना नीलालका मनोज्ञना सा मुक्ता रुचः प्रकटकन्दभिसां कुरन्ती मुक्ता प्रकटकन्दभिसां कुरन्ती कारुण्यमम्बमकरं दति कामकोटि कारुण्यमम्बमकरं दति कामकोटि मन्ये ततः कमलमेव विलोचनं ते मन्ये ततः कमलमेव विलोचनं ते